श्री श्रीवेङ्कटेश्वरस्वामी वज्रकवचं मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यां तथैव कवचं मम सहस्रशीर्षा पुरुषो शिरोवतु प्राणेशः प्राणनिलयः प्राणात् रक्षतु मे हरिः काशरात्सूतनाथ आत्मानं मे सदावतु देवदेवोत्तमोपाया देवं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजानीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु ययेतद्वज्रकवचं भेद्यं वेङ्कटेसितुः सायं प्रातः पटेन्नित्यं मृत्युं तरति निर्भयः इति श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रं सम्पूर्णम्